गणनाथ नमस्तुभ्यं करुणासागर प्रभो। अनाथनाथ विघ्नेश त्राहि मां भक्तवत्सल। सिद्धिबुद्धिसमायुक्तं देवदेवं दयानिधिं भजामि शरणं नित्यं गौरीपुत्रं विनायकम्। मङ्गलं ते गणाधीश मङ्गलं विघ्ननाशन। मङ्गलं भक्तपालाय मङ्गलं मोदकप्रिय। सर्वमङ्गलमाङ्गल्यं सर्वसिद्धिप्रदायकं भक्तानां कामदं नित्यं वन्दे श्रीगणनायकम्। जय गणेश जगद्वन्द्य जय विघ्न विनाशक जय भक्तप्रियो देव जय सिद्धिप्रदायक। भक्त्या पठति यो नित्यं स्तुतिमेतां समाहितः। तस्य सौख्यं च सम्पत्ति भवेद् गणपते कृपात्। श्रीगणेशाय नमः। श्रीगणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं। भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशेतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत्। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्। तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। वक्रतुण्ड महाकाय भक्तानुग्रहकारक। संकटानां विनाशाय सिद्धिबुद्धिप्रदायक। गौरीसूनु गणाध्यक्ष विघ्नराज नमोऽस्तु ते। भक्तानां दुःखहर्तारं त्वां वन्दे गजवक्त्रकम्। लम्बोदर दयानिधे मोदकप्रिय शाश्वत। मम कार्येषु सर्वेषु जय मङ्गलदायक। एकदन्त कृपा सिन्धु ज्ञानवैराग्यदायक। भयशोक विनाशाय त्वां नत्वा शरणं गतः। भालचन्द्र विनायक त्वमेव शरणं मम। सर्वविघ्नप्रशमनं कुरु मे गणनायक। प्रातः काले पठे नित्यं भक्त्या यः श्रद्धान्वितः। तस्य सिद्धिर्भवेत् शीघ्रं गणेशस्य प्रसादतः।
श्रीगणेशाय नमः। विघ्नेश्वरं विश्ववरं वरदं भक्तवत्सलं स्मरामि सततं देवं सर्वसङ्कटनाशनम्। गजाननं गणाध्यक्षं सिद्धिबुद्धिप्रदायकं भक्तानां हृदये नित्यं वसन्तं वन्दे विनायकम्। एकदन्तं महाप्राज्ञं लम्बोदरमनामयम् दुःखदारिद्र्यनाशाय नमामि गणनायकम्। मोदकप्रियदेवेशं मङ्गलानां प्रदायकं मम कार्याणि सर्वाणि सफलानि कुरुष्व भो। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। त्वदीयं चरणं नाथ शरण्यं भक्तवत्सलम् सङ्कटार्णवं मग्नस्य रक्ष मां गणनायक। यः पठेत् श्रद्धया नित्यं स्तुतिमेतां समाहितः तस्य विघ्नाः प्रणश्यन्। नाथ नमस्तुभ्यं करुणासागर प्रभो अनाथनाथ विघ्नेश त्राहि मां भक्तवत्सल। सिद्धिबुद्धिसमायुक्तं देवदेवं दयानिधिं भजामि शरणं नित्यं गौरीपुत्रं विनायकम्। मङ्गलं ते गणाधीश मङ्गलं विघ्ननाशन मङ्गलं भक्तपालाय मङ्गलं मोदकप्रिय। सर्वमङ्गलमाङ्गल्यं सर्वसिद्धिप्रदायकं भक्तानां कामदं नित्यं वन्दे श्रीगणनायकम्। जय गणेश जगद्वन्द्य जय विघ्न विनाशक जय भक्तप्रियो देव जय सिद्धिप्रदायक। भक्त्या पठति यो नित्यं स्तुतिमेतां समाहितः तस्य सौख्यं च सम्पत्ति भवेद् गणपते कृपात्। श्रीगणेशाय नमः। श्रीगणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशेतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्ष
विनाशार्थी लभते गतिम् जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभेत् संवत्सरेण सिद्धिं च लभते नात्र संशयः अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः वक्रतुण्डमहाकाय भक्तानुग्रहकारक सङ्कटानां विनाशाय सिद्धिबुद्धिप्रदायक गौरीसूनु गणाध्यक्ष विघ्नराज नमोऽस्तु ते भक्तानां दुःखहर्तारं त्वां वन्दे गजवक्त्रकम् लम्बोदर दयानिधे मोदकप्रिय शाश्वत मम कार्येषु सर्वेषु जयमङ्गलदायक एकदन्तकृपा सिन्धु ज्ञानवैराग्यदायक भयशोकविनाशाय त्वां नत्वा शरणं गतः भालचन्द्रविनायक त्वमेव शरणं मम सर्वविघ्नप्रशमनं कुरु मे गणनायक प्रातः काले पठे नित्यं भक्त्या यः श्रद्धान्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशस्य प्रसादतः श्रीगणेशाय नमः विघ्नेश्वरं विश्ववरं वरदं भक्तवत्सलं स्मरामि सततं देवं सर्वसङ्कटनाशनम् गजाननं गणाध्यक्षं सिद्धिबुद्धिप्रदायकं भक्तानां हृदये नित्यं वसन्तं वन्दे विनायकम् एकदन्तं महाप्राज्ञं लम्बोदरमनामयम् दुःखदारिद्र्यनाशाय नमामि गणनायकम् मोदकप्रियदेवेशं मङ्गलानां प्रदायकं मम कार्याणि सर्वाणि सफलानि कुरुष्व भो वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा त्वदीयं चरणं नाथ शरण्यं भक्तवत्सलम् सङ्कटार्णवं मग्नस्य रक्ष मां गणनायक यः पठेत् श्रद्धया नित्यं स्तुतिमेतां समाहितः नाथ नमस्तुभ्यं करुणासागर प्रभो अनाथनाथ विघ्नेश त्राहि मां भक्तवत्सल सिद्धिबुद्धिसमायुक्तं देवदेवं दयानिधिं भजामि शरणं नित्यं गौरीपुत्रं विनायकम् मङ्गलं ते गणाधीश मङ्गलं विघ्ननाशन मङ्गलं भक्तपालाय मङ्गलं मोदकप्रिय सर्वमङ्गलमाङ्गल्यं सर्वसिद्धिप्रदायकं भक्तानां कामदं नित्यं वन्दे श्रीगणनायकम् जय गणेश जगद्वन्द्य जय विघ्नविनाशक जय भक्तप्रियो देव जय सिद्धिप्रदायक भक्त
भक्त्या पठति यो नित्यं स्तुतिमेतां समाहितः तस्य सौख्यं च सम्पत्ति भवेद् गणपते कृपात्। श्री गणेशाय नमः। श्री गणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम् लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं नवमं भालचन्द्रं च दशमं तु विनायकम् एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशेतानि नामानि त्रिसन्ध्यं यः पठेन्नरः न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभे संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत् तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। वक्रतुण्ड महाकाय भक्तानुग्रहकारक संकटानां विनाशाय सिद्धिबुद्धिप्रदायक। गौरी सूनु गणाध्यक्ष विघ्नराज नमोऽस्तुते भक्तानां दुःखहर्तारं त्वां वन्दे गजवक्त्रकम्। लम्बोदर दयानिधे मोदकप्रिय शाश्वत मम कार्येषु सर्वेषु जयमङ्गलदायक। एकदन्त कृपा सिन्धु ज्ञानवैराग्यदायक भयशोक विनाशाय त्वां नत्वा शरणं गतः। भालचन्द्र विनायक त्वमेव शरणं मम सर्वविघ्नप्रशमनं कुरु मे गणनायक। प्रातः काले पठे नित्यं भक्त्या यः श्रद्धान्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशस्य प्रसादतः। श्री गणेशाय नमः। विघ्नेश्वरं विश्ववरं वरदं भक्तवत्सलं स्मरामि सततं देवं सर्वसङ्कटनाशनम्। गजाननं गणाध्यक्षं सिद्धिबुद्धिप्रदायकं भक्तानां हृदये नित्यं वसन्तं वन्दे विनायकम्। एकदन्तं महाप्राज्ञं लम्बोदरमनामयम् दुःखदारिद्र्यनाशाय नमामि गणनायकम्। मोदकप्रियदेवेशं मङ्गलानां प्रदायकं मम कार्याणि सर्वाणि सफलानि कुरुष्व भो। वक्रतुण्ड महाकाय सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे
सर्वकार्येषु सर्वदा। त्वदीयं चरणं नाथ शरण्यं भक्तवत्सलम्। सङ्कटार्णवं मग्नस्य रक्ष मां गणनायक। यः पठेत् श्रद्धया नित्यं स्तुतिमेतां समाहितः। नाथ नमस्तुभ्यं करुणासागर प्रभो। अनाथनाथ विघ्नेश त्राहि मां भक्तवत्सल। सिद्धिबुद्धिसमायुक्तं देवदेवं दयानिधिं भजामि शरणं नित्यं गौरीपुत्रं विनायकम्। मङ्गलं ते गणाधीश मङ्गलं विघ्ननाशन। मङ्गलं भक्तपालाय मङ्गलं मोदकप्रिय। सर्वमङ्गलमाङ्गल्यं सर्वसिद्धिप्रदायकं भक्तानां कामदं नित्यं वन्दे श्रीगणनायकम्। जय गणेश जगद्वन्द्य जय विघ्नविनाशक जय भक्तप्रियो देव जय सिद्धिप्रदायक। भक्त्या पठति यो नित्यं स्तुतिमेतां समाहितः। तस्य सौख्यं च सम्पत्ति भवेद् गणपते कृपात्। श्रीगणेशाय नमः। श्रीगणेशाय नमः। प्रणम्य शिरसा देवं गौरीपुत्रं विनायकम्। भक्तावासं स्मरे नित्यम् आयुः कामार्थसिद्धये। प्रथमं वक्रतुण्डं च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्थकम्। लम्बोदरं पञ्चमं च षष्ठं विकटमेव च। सप्तमं विघ्नराजेन्द्रं धूम्रवर्णं तथाष्टमं। नवमं भालचन्द्रं च दशमं तु विनायकम्। एकादशं गणपतिं द्वादशं तु गजाननम्। द्वादशेतानि नामानि त्रिसन्ध्यं यः पठेन्नरः। न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभो। विद्यार्थी लभते विद्यां धनार्थी लभते धनं। पुत्रार्थी लभते पुत्रान् मोक्षार्थी लभते गतिम्। जपेत् गणपतिस्तोत्रं षड्भिर्मासैः फलं लभे। संवत्सरेण सिद्धिं च लभते नात्र संशयः। अष्टभ्यो ब्राह्मणेभ्यश्च लिखित्वा यः समर्पयेत्। तस्य विद्या भवेत् सर्वा गणेशस्य प्रसादतः। वक्रतुण्डमहाकाय भक्तानुग्रहकारक। सङ्कटानां विनाशाय सिद्धिबुद्धिप्रदायक। गौरीसूनु गणाध्यक्ष विघ्नराज नमोऽस्तु ते। भक्तानां दुःखहर्तारं त्वां वन्दे गजवक्त्रकम्। लम्बोदर दयानिधे मोदकप्रिय शाश्वत। मम कार्येषु सर्वेषु जय मङ्गलदायक। एकदन्त कृपा सिन्धु ज्ञान वैराग्यदायक।
भयशोकविनाशाय त्वां नत्वा शरणं गतः भालचन्द्रविनायक त्वमेव शरणं मम सर्वविघ्नप्रशमनं कुरु मे गणनायक प्रातः काले पठे नित्यं भक्त्या यः श्रद्धान्वितः तस्य सिद्धिर्भवेत् शीघ्रं गणेशस्य प्रसादतः श्रीगणेशाय नमः विघ्नेश्वरं विश्ववरं वरदं भक्तवत्सलं स्मरामि सततं देवं सर्वसङ्कटनाशनम् गजाननं गणाध्यक्षं सिद्धिबुद्धिप्रदायकं भक्तानां हृदये नित्यं वसन्तं वन्दे विनायकम् एकदन्तं महाप्राज्ञं लम्बोदरमनामयम् दुःखदारिद्र्यनाशाय नमामि गणनायकम् मोदकप्रियदेवेशं मङ्गलानां प्रदायकम् मम कार्याणि सर्वाणि सफलानि कुरुष्व भो वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा त्वदीयं चरणं नाथ शरण्यं भक्तवत्सलम् सङ्कटार्णवं मग्नस्य रक्ष मां गणनायक यः पठेत् श्रद्धया नित्यं स्तुतिमेतां समाहितः